यस्त्वात्मरतिरेव स्यात् यस्त्वात्मरतिरेव स्यात् आत्मतृप्तश्च मानवः आत्मन्येव च सन्तुष्टः तस्य कार्यं न विद्यते। यस्त्वात्म यस य पराघात आधा स उसको आधा त यस यस फिर आधा त यस्त यानी आगे आधा त को वा जोड़ा हुआ है। यस त्वा यस त्वा यस्त्वा यस्त्वात्म यस्त्वा आगे त्म यस्त्वात्म यस्त्वात्मरतिरेव स्यात् रतिरेव स्यात् रतिरेव स्यात् रेवस याद स्याद स्याद आधा स उसको याद। यस्त्वात्म यस त्वात्म रतिरेव यस त्वात्म यस त्वात्म रतिरेव तीरस्व रतिरेव आगे स्याद स्याद। बोलते समय यस्त्वात्मरतिरेव स्यात् आत्मतृप्तश्च मानवः आत्म तृप्तश्च आत्म तृप्तश्च तृप तृप आधा प तश्च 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 आत्मतृप्तश्च आत्मतृप्तश्च मानवः आत्मन्येव च आत्मन् आत्मन् येव च य यज्ञ का ये आत्मन्येव च नहीं आत्मन्येव च नहीं बोलना आत्मन येव आत्मन येव च पूरा आगे का च पूरा आत्मन्येव च संतुष्टस् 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 तस्य कार्यं न विद्यते तस्य तस्य तस् आधा स उसको य तस्य तस्य कार्यं न विद्यते तस्य कार्यं न विद्यते। पूरा श्लोक। यस्त्वात्मरतिरेव स्यात् आत्मतृप्तश्च मानवः आत्मन्येव च सन्तुष्टः आत्मन्येव च सन्तुष्टः तस्य कार्यं न विद्यते।